हरि ओम श्री गुरुभ्यो नमः महापेरियवा शरणम् संक्षेप रामायणम् वर्स 35 गत्वा तु स महात्मानम् गत्वा तु स महात्मानम् रामं सत्यपराक्रमम् रामं सत्यपराक्रमम् अयाचद् भ्रातरं रामम् अयाचद् भ्रातरं रामम् आर्यभावपुरस्कृतः आर्यभावपुरस्कृतः गत्वा तु स महात्मानम् रामं सत्यपराक्रमम् गत्वा तु स महात्मानम् रामं सत्यपराक्रमम् अयाचद् भ्रातरं रामम् आर्यभावपुरस्कृतः अयाचद् भ्रातरं रामम् आर्यभावपुरस्कृतः गत्वा तु स महात्मानम् रामं सत्यपराक्रमम् अयाचद् भ्रातरं रामम् आर्यभावपुरस्कृतः